उपस्थितिपत्रं नास्ति खलु? कियत्पर्यन्तं भावविकाराः समाप्ताः। अस्तु। षड्भावविकार न प्रतिषेधति नश्यति इत्यस्य अर्थं विवृतवान् अस्ति। ततः परं सामान्यतः अस्माकम् एवं दृश्यते अन्येपि भावाः सन्ति इति। तेषां का कथा इति प्रश्नः तदा दर्शयति। अतः अन्ये भावविकाराः एतेषामेव विकाराः भवन्ति इति स्म आह। अन्ये भावविकाराः सर्वे एव तेषामेव विकाराः इति वक्तव्यम्। किन्तु कस्य भावस्य कुत्र कुत्र अन्तर्भावः इति तु आलोचनीयमस्ति। तत्तु कुत्रचित् तथा सम्यक् लिखितं न दृश्यते, किञ्चित् प्रदर्शितं दृश्यते। यथा जायते इत्यस्ति। जायते नाम उत्पद्यते, सम्भवति, अथवा निष्पद्यते इत्यादि क्रियापदैः यः अर्थः स एव जायते इत्यनेन उच्यते इति। पुनः अस्ति इति उच्यते। अस्ति नाम अन्येपि शब्दाः सन्ति खलु, भवति, विद्यते, वर्तते, आस्ते, तिष्ठति इत्यादि अन्ये शब्दाः। अर्थात् अस्तिभावस्यैव विकारः, अर्थात् साक्षात् अस्तिभाव एव इति नार्थः, तद्भावसम्बद्धः, विकारभूतः। अन्यदस्ति यथा गच्छति इति शब्देन उच्यमानः भावः कस्य भावस्य विकारः इति शीघ्रं न स्फुरति। गच्छति गच्छति विपरिणमते वा वर्धते वा एवं तत्रैव कुत्रचित् अन्तर्भूयात्। तत् आलोचनीयमस्ति। तत् कुत्रचित् व्याख्यानेषु तथा दीर्घविवरणं न लभ्यते, किञ्चित् प्रदर्शनमात्रं क्रियते। नश्यति इति स्वीकृतं, म्रियते इति दर्श्यते, तावदेव प्रदर्श्यते। भावास्तु अनेके सन्ति। पठति, शृणोति, लिखति, खादति, अनेके भावाः सन्ति। ते साक्षात् ते एव भावाः इति नार्थः, तद्भावसम्बद्धाः भावाः। तस्मात् कथयति अतः अन्ये भावविकाराः एतेषामेव विकाराः भवन्ति इति आह स्म, नाम उक्तवान्। स्म इत्यस्ति खलु, स्म लट् स्मे इति आह स्म। अर्थात् एवं वार्षायणिः उक्तवान् इत्येव अर्थः। षड्भावाः सन्ति इति यः उक्तवान् अस्ति स एव एतदप्युक्तवान् इत्यर्थः भवति। एवं भावं निरूप्य सः नामपदस्य आख्यातस्य च अर्थं समापयति। नाम किम् इति पूर्वम् उक्तवान्, गौरश्वः पुरुषो हस्ते इति। तत्र तथा कश्चित् विवादः नास्ति इति कारणात् तस्य वृद्धिं न कृतवान्। महत्विवरणं किमपि तस्य नास्ति, किन्तु आख्यातस्य किञ्चित् विवरणम् इदानीं दर्शितवान्। षड्भावविकाराः सन्ति इति प्रदर्शितवान्। तदनन्तरम् उपसर्गाः निरूप्यन्ते। उपसर्गाः
इदानीं वदति न निर्बद्धाः उपसर्गाः अर्थान् निराहुरिति शाकटायनः। शाकटायनः अयं कः इति न ज्ञायते शीघ्रमेव। वैयाकरणोऽपि भवितुमर्हति, प्रायः स्यात्, वैयाकरणे एव स्यात्। शाकटायनः इति आगच्छति खलु, व्याकरणे अपि अस्ति। अयं शाकटायनः भवितुमर्हति। शाकटायनः इत्येव प्रायः गोत्रनामधेयमेव स्यात्। शाकटायनः, स्फोटायनः, एवं शाकटायनः, बादरायणः। गोत्रनाम सम्यक्, यतोहि सः कः इति न ज्ञायते। किन्तु अहं स एव अस्मि इति दर्शयितुं यदि इच्छति तर्हि तद् नामधेयं न युक्तं। यथा अस्माभिः कुत्रचित् आर्टिकल् दीयते चेत् छात्रः इति लिख्यते चेत् किं भवति? महत् फलं नानुभूयते। दर्शनं मास्तु इति चेत् छात्रः इति भवति। एवमेव अत्र तत् गुम्नामी इत्युच्यते। गुम्नामी नाम तत् नाम किम् इति न ज्ञायते, नाम रहस्यम्, इच्छा नास्ति। एते तादृशाः अस्माकं भारतीयानां पूर्वम् एवमेव आसीत्। स्वपरिचयम् अधिकं वक्तुं न इच्छन्ति स्म। अत एव स्वग्रन्थेषु तथा महान् परिचयः कोऽपि न भवति स्म। यतोहि भारतीयानां संस्कृतिरेव अभिमानस्य निराकरणे एव पर्यवस्यति। अभिमानमेव काल्पनिकं मन्यन्ते। अभिमानकारणादेव संसारः इति शास्त्रस्य निश्चयः अस्ति। अहम् ईदृशः अस्मि इति यत् ग्रहणं दृढीकृतम् अस्माभिः, तेनैव सर्वं सम्बद्धं जातम्। संसारोऽयम् आगतः। अहम् ईदृशः इति यत् ग्रहणं न करोति तर्हि किमपि नास्ति। विद्धि व्याध्यभिमानग्रस्तम्। अभिमान एव अस्य कारणं। तस्मात् आत्मानं किञ्चित् अप्रधाने कुर्वन्ति स्म। लोकस्तरे तु आत्मग्रहणं नाम केवलात्मग्रहणं न भवति। केवलात्मग्रहणे सति अहं सः इत्येव न तिष्ठति। सः नास्ति इति कारणात् अहमपि न तिष्ठति। यत्किञ्चित् उपाधिपूर्वकमेव अहम् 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 इति गृहीतं भवति। किन्तु तादृशस्य अहं प्रत्ययस्य वृद्धिं न इच्छन्ति अस्माकं पूर्विकाः। तस्मात् कुत्रचिदपि स्वपरिचयं बहु न वर्णयन्ति स्म। किन्तु अस्मिन् काले तथा नास्ति। परिचयं बहु वर्णयितुम् इच्छन्ति। एषा पाश्चात्यदृष्टिः। पाश्चात्यदृष्टौ भौतिकपरिचयः एव महान् भवति। तेषाम् अधिकं किमपि न भवति। किञ्चिदस्ति चेदपि बहु कृत्वा दर्शयति। तत् मम मम इति मन्यते। कश्चित् अहं नाम वक्तुं नेच्छामि, कश्चित् अत्र योगं किञ्चित् वक्तुमागतः पाश्चात्यः। अत्र पूर्वस्मिन् सत्रे योगं निरूपयितुम् आगतः। तेन अस्माकं बाल्यकाले ज्ञाताः अंशाः एव एकत्र सङ्कलिताः आसन्। तत् पत्रं सः प्रदत्तवान् सभायाम्। अन्ते कथयति तत् पत्रं भवद्भिः कुत्रचित् मन्नामोल्लेखं विना तस्य कोट् कर्तुं न शक्यते। पत्रस्थम् अंशं भवन्तः यदि उल्लिखन्ति तर्हि मन्नाम उक्त्वा अस्य आर्टिकल् मध्ये एवं लिखितम् इति वक्तव्यमिति सः भारतमागत्य आज्ञापयति। एषा तुच्छा दृष्टिः पाश्चात्यानाम्। अत्रैव कीदृश अभिमानः अयं। तेन किं साधितं? मम छात्रावस्थायां बाल्यकाले एव तादृशं ज्ञानं प्राप्तमासीत्। इतोपि पूर्विकाः अर्भकावस्थायामेव प्राप्तवन्तः स्युः, न ज्ञायते। तस्मात् ज्ञानं नाम कस्यचित् स्वीयं वस्तु नास्ति। ज्ञानम् अपौरुषेयं।
कस्यचित् तत् मम एतत् इति वक्तुं न पाश्चात्यानां दृष्टिः तथा गता अस्ति। पेटेण्ट् इत्युच्यते। पेटेण्ट् स्वीकृत्य किं करोति पाश्चात्याः? अर्थात् एषः सूर्यः मम, चन्द्रः मम इतिवत् पाश्चात्य इत्थमेव इदानीं प्रवृत्ताः सन्ति, किन्तु भारतीयानां दृष्टिः तद् विरुद्धः। तत् मम न, ममेति बध्यते जन्तुः, निर्ममेति विमुच्यते इति। तस्मात् परिचयः अपि अस्माकम् अल्पः एव। अहं कश्चित् नास्मि इति आत्मानम् अप्रधानीकृत्य एव व्यवहरन्ति स्म। अत एव साहित्यशास्त्रे व्यञ्जनावृत्तेः तथा माहात्म्यं। व्यञ्जनावृत्तौ किम् अस्ति? शब्दः अर्थश्च स्वम् अप्रधानीकृत्य अन्यं कञ्चन अर्थम् अभिव्यञ्जयतः, स च अर्थः विवक्षितः तात्पर्यभूतः। शब्दः अर्थश्च स्वम् अप्रधानीकृत्य यत्र अन्यमर्थम् अभिव्यञ्जयतः तत्र अस्ति व्यञ्जनावृत्तिः इति ध्वन्यालोके उक्तम्। यदि शब्दः अर्थ एव अहं प्रधानः इति मन्यते तर्हि वाच्यस्तरे एव सः अर्थः तिष्ठति, येन चमत्कारो न भवति। तस्मात् साहित्यदिशा किं भवति? जगत् वाच्यार्थः इत्युच्यते, ब्रह्म व्यङ्ग्यार्थः इत्युच्यते, जगता अभिव्यङ्ग्यं ब्रह्म इति। एवं दृष्टिः अस्ति। तस्मात् अस्माकं दृष्टिः अत्यन्तं भिन्ना। तस्मात् अत्र शाकटायनः अस्माकं क्लेशः नास्ति। अपि च कोऽपि नालोचयति यत् शाकटायनः कस्मिन् काले स्यात्, कुटुम्बमस्य किं स्यात् इति। पाश्चात्य आलोचयन्ति, वयं नालोचयामः। शाकटायनेन एवम् उक्तम्, उपसर्गाः निर्बद्धाः, निर्बद्धाः नाम अबद्धाः इत्यर्थः। अबद्धाः नाम धातुना साकम् असंयुक्ताः। उपसर्गाः अर्थान् न निराहुः, अर्थान् न निश्चप्रचं कथयन्ति, निश्चयेन न कथयन्ति। धातुना असंबद्धाः उपसर्गाः, निर्बद्धाः नाम अबद्धाः, अर्थान् न निराहुः न कथयन्ति, निश्चप्रचम् अर्थं न कथयन्ति। अर्थात् प्र परा अप एवं यत् लिष्ट् अस्ति अस्माकं, तादृश अवस्थायां ते अर्थान् न प्रतिपादयन्ति। न निर्बद्धाः उपसर्गाः अर्थान् निराहुः, अर्थान् न निराहुः इत्यन्वयः। न निराहुः इति शकटायनः उक्तवान्। अर्थात् क्रियापदेन साकं यदा योगः जायते तदा एव ते अर्थान् प्रतिपादयन्ति इति अस्य अभिप्रायः। वैयाकरणानामपि सर्वेषां न स्यात्, केषाञ्चित् मते तथा स्वीय अर्थः अस्य कोऽपि नास्ति इति। तस्मात् सः क्रियापदेन साकं युक्तः नास्ति चेत् सः अर्थं न प्रतिपादयति। क्रियापदेन युक्तश्चेत् क्रियापदे स्थितमेव कञ्चिदर्थम् अभिव्यञ्जयति इति। तस्मात् तेषाम् अर्थप्रतिपादकत्वं न अङ्गीकृतम्, अर्थस्य द्योतकत्वम् अङ्गीकृतम् अन्यान्यशास्त्रे। द्योतकाः ते इत्युक्तं खलु, अर्थस्य द्योतकाः। अर्थात् क्रियापदे अनेके अर्थाः गूढतया सन्ति। एवं प्राद्युपसर्गाः किं कुर्वन्ति? तत् योगं प्राप्य तत्रत्यं कञ्चिदर्थम् उद्घाट्य विशिष्य एवं प्रदर्शयन्ति। अयमर्थः अत्र इति। स च अर्थः वस्तुतः क्रियापदेव आसीत् पूर्वं गूढतया। तस्मात् ते अर्थस्य द्योतकाः इत्युक्तं, वाचकाः इति न उक्तम्। अत्र कथयति सः क्रियापदेन युक्तो नास्ति चेत् अर्थं न प्रतिपादयति।
नामाख्यातयोस्तु कर्मोपसंयोगद्योतकाः भवन्ति। तर्हि तेषां कार्यं किम् इति प्रश्नः। कार्यं किम् इति चेत् नाम्नः अपि च आख्यातस्य कर्मोपसंग्रहद्योतकाः भवन्ति। इदानीम् आरम्भः अस्ति। केचित् पारिभाषिकशब्दाः निरुक्तशास्त्रे सन्ति, तेषां विलक्षण एव अर्थः अस्ति। अत्र कर्म इति शब्दः अस्ति, कर्मोपसंग्रहः इति। कर्म नाम अर्थः इत्यर्थः। यत् मीनिङ्ग् इति अस्माभिः आङ्ग्लभाषया उच्यते, सः अर्थः कर्मशब्देन निरुक्तशास्त्रे व्यवह्रियते। यतोहि शब्दस्य कर्म अर्थः। शब्दः अर्थं प्रतिपादयति इत्यत्र कर्म अर्थस्य भवति खलु विभक्ति। शब्दः अर्थं प्रतिपादयति इति कारणात् तत्र कर्म कर्म नाम अर्थः इत्यर्थः निरुक्तशास्त्रे। तर्हि किं ते अर्थान् न प्रतिपादयन्ति किम्? तेषां कोऽपि अर्थः नास्ति किम् इति चेत् वदति तेषाम् अर्थः नास्ति वस्तुतः। ते केवलं नाम्नः आख्यातस्य च विलक्षणम् अर्थं द्योतयन्ति। अर्थात् अन्यान्य अर्थानामपि सम्बन्धः क्रियापदस्य भवति इति दर्शयति। यथा प्रसिद्धश्लोकः अस्ति खलु, धात्वर्थो बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत् इति। हृन्यहरणे इति वस्तुतः धातुः। हृन्यहरणे हरणार्थकः अयं धातुरस्ति, किन्तु हरणे इति अयं सामान्याकारेण निर्देशः इत्यर्थः। अत्र अनेके अर्थाः सन्ति। हृन् इत्यत्र अनेके अर्थाः सन्ति। सामान्याकारेण एषः निर्दिष्टः अस्ति। प्रसङ्गानुसारं भिन्नः भिन्नः अपि अर्थः अत्र सिद्धो भवति। तर्हि भिन्नस्य अर्थस्य ग्रहणं कथं कर्तव्यम् इति प्रश्नः। कथं कर्तव्यम् इति चेत् उपसर्गः आनेतव्यः। तदा अन्यान्य अर्थानां तत्र प्रकाशनं भवति। यथा अत्र सम्प्रति दण्डदीपः ज्वालितः अस्माभिः, तेन सामान्याकारेण अत्र प्रकाशः सिद्धो भवति। किन्तु अत्र इदानीम् अन्तः किम् अस्ति द्रष्टव्यम्। प्रकाशः अयं तथा पर्याप्तो नास्ति। तदर्थम् अन्यत् टार्च् किमपि स्वीकृत्य एवम् अवलोकनं कुर्मः। तेन सामान्याकारेण प्रदर्शितं वस्तु विशिष्टाकारेण किञ्चित् दर्शयति टार्च्। एवमेव हृन्यहरणे इति धातुरस्ति, तत्र पुर इत्युपसर्गः अस्ति चेत् प्रहरति, अयम् अर्थः भिन्नः। तर्हि प्रहारार्थः अत्र निगूढः एव अस्ति, किन्तु प्र इत्युपसर्गयोजनेन प्रहारार्थस्यैव हाइलाइट् भवति। वि इत्युपसर्गेण विहारे इति अर्थः गूढतया अत्र आसीत्, तस्यैव हाइलाइट् क्रिया भवति। तर्हि कर्म उपसंग्रह, कर्म नाम अर्थः, तस्य उपसंग्रहः नाम धात्वर्थेन साकं तत्सम्बन्धः। धातुना साकम् अन्यस्य अर्थस्य उपसंग्रहः, संयोगः, सम्बन्धः, तस्य सम्बन्धस्य द्योतकाः एते भवन्ति। सम्बन्धस्य द्योतकाः भवन्ति चेत् सम्बन्धः ज्ञायते। सम्बन्धज्ञानादनन्तरम् अस्य अर्थः अयम् इति स्वयमेव प्रतीतिर्भवति। नाम आख्यातयोः, नाम नाम द्रव्यवाचकशब्दः, आख्यातं नाम क्रियावाचकशब्दः। नामाख्यातयोः कर्मोपसंयोगद्योतकाः भवन्ति। कुत्रचित् नाम्नः अपि तथा भवति। यथा कालिदासादिभिः प्रयुक्तं रघुप्रवीरः इति। प्रवीरः नाम्ना साकम् उपसर्गस्य प्रयोगः अस्ति, प्रवीरः।
तदा अस्य अर्थः उच्यते प्रकृष्टः वीरः इति। तर्हि प्रकृष्टवीरः इति अभिप्रायः वीरशब्दस्य यद्यपि अस्ति, तस्य स्फुटीकरणार्थं प्र इत्युपसर्गः अत्र प्रयुक्तः, तेन अस्य अर्थस्य सम्बन्धः तेन शब्देन साकम् अस्ति इति बहु सम्यक् उक्तं भवति इति दर्शयति। नाम आख्यातयोस्तु कर्मोपसंग्रहद्योतकाः भवन्ति, किन्तु नामपदे साकं तेषां सम्बन्धः विरलः, अधिकः नास्ति। कदाचित् कृदन्तशब्दैस्तु सर्वदा तिष्ठति। नामाख्यातयोस्तु कर्मोपसंयोगद्योतकाः भवन्ति इति शाकटायनः उक्तवान्। तर्हि तेषां स्वकीयः अर्थः कोऽपि नास्ति, एते केवलम् अत्रन्त्यं विशिष्टम् अर्थं द्योतयन्ति, तस्मात् ते अर्थस्य द्योतकाः इति आगतम्। अर्थास्तु क्रियापदे एव अर्थः अस्ति, अर्थः क्रियापदे एव अस्ति, किन्तु तस्य प्रदर्शनमात्रं सः करोति इति उक्तवान्। किन्तु अयं पूर्वपक्षः निरुक्तशास्त्रे। शाकटायनाभिप्रायः यः अस्ति सः पूर्वपक्षः। इदानीं पूर्वपक्षस्य निराकरणं करोति। निराकरणं कर्तुं गार्ग्यस्य मतम् उल्लिखति। वचाः पदार्थाः भवन्ति इति गार्ग्यः। गार्ग्यः इति प्रायः कश्चित् पूर्वनिरुक्तकारः स्यात्। शाकटायनः अपि निरुक्तग्रन्थं कृतवान् स्यात्, अस्माभिर्न ज्ञायते। व्याकरणशास्त्रे तु सः अष्टाध्याय्याम् उल्लिखितः इति कारणात् किञ्चित् अस्माभिर्ज्ञायते, तस्य ग्रन्थस्तु इदानीं न लभ्यते। वचाः नाम विलक्षणाः नाना। उच्चावच शब्दस्य वस्तुतः लोके अर्थः अस्ति उच्चं नाम उन्नतम्, अवचं नाम अवनतम्, एवम् उच्चावचम्। उच्चावचवचाः अर्थाः भवन्ति अस्य इति गार्ग्यः वदति। अर्थात् प्रादीनामेव अर्थाः सन्ति इत्यर्थः। तेषाम् अर्थाः न सन्ति इति शाकटायनः, अर्थाः सन्ति इति गार्ग्यः। तर्हि एषः पक्षः एव यास्कस्यापि पक्षः। प्रादीनाम् अर्थाः सन्ति। तद्य येषु पदार्थः प्राहुः इमे तन्नामाख्यातयोरर्थविकरणम्। किञ्चित् मतभेदः, अधिकमतभेदः नास्ति। एते किं कुर्वन्ति इति चेत् अर्थस्य विकरणं नाम विकरणं विशेषः अथवा विकारः। विकरणम् आहुः नाम्नः आख्यातस्य च विकरणम् विशेषम् आहुः वदन्ति। तस्मात् येषु यः पदार्थः अस्ति तत् नाम्नः आख्याते, ते नाम्नः आख्यातस्य च विकारम् आहुः प्राहुः। तर्हि तेषु पदार्थः अस्ति इति कथयति। 20 गणिताः सन्ति खलु प्रायः। 22 गणिताः। किन्तु निस् दुस् इत्यनयोर्ग्रहणम् अत्र नास्ति इति मन्ये।
निरुक्तशास्त्रे निस् दुस् इत्यनयोर्नास्ति। तस्मात् 20 इति मन्ये अत्र। निरुक्तशास्त्रे निस् दुस् इति तु नास्ति, तथा मन्ये। उपसर्गे अत्रैव श्लोकः प्रदत्तः अस्ति व्याख्याने। उपसर्गेण धात्वर्थो बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत्। उपसर्गेण धात्वर्थः बलादन्यत्र नीयते इति प्राचीनश्लोकः किं करोति? शाकटायनपक्षमेव दृढीकरोति। धात्वर्थः अन्यत्र अन्यत्र नीयते, अर्थः कुत्र अस्ति चेत् धातौ एव अर्थः अस्ति। उपसर्गस्य अर्थः नास्ति। सः केवलं ड्रैवर्, केवलं चालयति, तत्काले तत्र स्थित्वा चालयति, ड्रैविङ्ग् करोति। तस्य तत् स्वीयं किमपि तत्र नास्ति। सः कार् चालकवत् तिष्ठति, तस्य स्वीयं यानं नास्ति, स्वामी भिन्नः। तस्मात् अर्थाः अनेके सन्ति चेदपि अनेके अर्थाः क्रियापदस्य एव अर्थः। एते किं प्रादयः किं कुर्वन्ति? तं तम् अर्थान् निश्चिन्वन्ति। अत्र एषः अर्थः ग्राह्यः इति अर्थस्य द्योतनमात्रं कुर्वन्ति। तस्मात् बलादन्यत्र नीयते। किन्तु अन्यः कश्चित् प्राचीनश्लोकः अस्ति, धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते। धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते। तमेव विशिनष्ट्यन्यः, विशिनष्टि विशेषयति, तमेव विशिनष्ट्यन्यः उपसर्ग गतिस्त्रिधा। हिंदी व्याख्याने अस्ति वा अत्र? नास्ति, किन्तु कुत्रचित् मया तु श्रुतं पठितमेवं तु अस्ति। धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते, तमेव विशिनष्ट्यन्यः उपसर्ग गतिस्त्रिधा इति अन्यः श्लोकः। अत्र किं भवति? तेषां स्वीयः अर्थः अस्ति इति वर्णितं भवति। धात्वर्थं कश्चित् बाधते, कश्चित् तमनुवर्तते, कश्चित् किं करोति? तस्यैव अर्थं विशिनष्टि, विशेषयति इत्यर्थः। यथा गच्छति आगच्छति, उभयत्रापि वस्तुतः गतिरेव अस्ति। तर्हि आङ् इत्युपसर्गः केवलं तत्र विशिनष्टि, विलक्षणगमनं प्रतिपादयति। कुत्रचित् तमेव अनुवर्तते, सत्यं तदपि भवति। लिखन्तु, विलिखन्तु, विलिखन्तु नाम विलक्षणतया इत्यादि कोऽपि अत्र अर्थः न विवक्षितः अस्माकं। विलिखति, लिखति विलिखति, अर्थात् धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते, तमेव अर्थम् अनुवर्तते। कुत्रचित् बाधते एव साक्षात्। यथा अत्र दृश्यते प्रहाराहार संहार विहार परिहारवत्, विलक्षण एव अर्थः आगच्छति। अर्थात् तस्य अर्थः यः वर्णितः अस्ति तं पूर्णतया बाधित्वा अन्यमेव अर्थं प्रतिपादयति। अत्र किम् अस्ति? प्रादीनां स्वीयः अर्थः अस्ति, स्व अर्थवत्ता अस्ति इति अस्मिन् श्लोके उक्तं भवति। एवम् एतत् श्लोकद्वयमपि प्राचीनमेव अस्ति, मतद्वयमपि तथैव इदानीं दृष्टं भवति। किन्तु तेषां स्वीयः अर्थः अस्ति इति यास्कस्यापि मतमस्ति। तस्मादिदानीम् एकैकस्यापि अर्थम् अग्रे दर्शयति। एकैकस्यापि अर्थः कः अस्ति इति। आङ् इत्युपसर्गस्य स्वार्थः कः? स्वीयः अर्थः। यथा अस्माभिः अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति स्वीकृतमस्ति, तद्रीत्या अस्मात् कः अर्थः ग्राह्यः इत्येत आङ् इत्युपसर्गस्य ग्रहणं प्रथमं कृतवान्। आङ्
आ इत्यर्वाग अर्थे। अर्वाक और अर्वाक नाम अत्र अस्यां दिशि इतः एवम् अर्थः अर्वाक। कोऽपि अर्थः अत्र प्रदत्तः अस्ति वा? भिन्नार्थः अर्वा आंग इधर, हिंदी अर्थ इधर। आंग आंग इति अर्वागर्थे, तस्मात् आयाति आगच्छति। गमनम् अत्र विवक्षितं भवति अस्माकं, ततः अत्र विवक्षितं भवति, तदा आगमनम् आयाति। किन्तु लोके सर्वत्र इत्थमेव अस्ति इति वक्तुं न शक्यते। तत्र वक्तुर्विवक्षापि अतीव प्रधानं भवति, किन्तु तथा सामर्थ्यमस्य अस्ति। आ इति अर्वागर्थे भवति इति उक्तवान्। इतः परं परा इत्येतस्य प्रातिलोम्यम्। परा इति उपसर्गद्वयम् एतस्यैव प्रातिलोम्यं वदन्ति इत्यर्थः। वदतः प्रातिलोम्यं नाम विरुद्धं विपरीतं वदन्ति, प्रातिलोम्यं वदन्ति। तर्हि प्रगतः परागतः नाम एतत् स्थानं त्यक्त्वा कुत्रचित् दूरं निर्गतः अस्ति इत्यर्थः। परागतः प्रगतः तत् दुर्गाचार्यव्याख्याने अपि तथैव प्रगतः परागतः इत्येव उच्यते। परा इत्येत इति एतस्य प्रातिलोम्यम्, एतस्य नाम आङ् इत्यस्य प्रातिलोम्यं विपरीतं वदन्ति। तर्हि परा इत्यस्य कः अर्थः उक्तः? प्रातिलोम्यं नाम किं जातं? हिंदी अर्थः प्रदत्तः उधर। वस्तुतः अत्र प्रधानतया वेददृष्ट्या अत्र अर्थः उच्यते, लोकेपि प्रायः तत् सङ्गच्छते। वैदिकदृष्ट्या एव तद् द्रष्टव्यमस्ति मुख्यतया। अभि इति आभिमुख्यम्, अभि इत्युपसर्गः अस्ति, तस्य अर्थः आभिमुख्यम्। आभिमुख्यम्, अभि इति आभिमुख्यम्। आभिमुख्यं नाम साम्मुख्यं, सम्मुखता। तस्मात् अभिगच्छति, अभिसरणम्। अभिसरणं नाम आभिमुख्येन चलनम् इत्यर्थः। अभिसरति इति प्रयोगः अस्ति, अभिसरणम् आभिमुख्येन चलनम्, अर्थात् कञ्चित् जनम् अन्विष्य वयं गच्छामश्चेत् अभिसरणम् इत्युच्यते। साहित्यशास्त्रेषु तस्य पारिभाषिकशब्दत्वेन ग्रहणमस्ति। अभिसारिका इति काचित् नायिका एव अस्ति, या कान्तम् अन्विष्य गच्छति, सा भवति अभिसारिका। तस्मात् तत्रापि स एव अर्थः अस्ति, आभिमुख्यार्थे एव प्रयोगः कृतः। कान्ताभिमुख्येन गच्छति, अभिसरति। अभि इति आभिमुख्यं वदति। प्रति इत्येतस्य प्रातिलोम्यम्, एतस्य प्रातिलोम्यं प्रति इति। एतस्य नाम अभि इत्यस्य, अभि इत्यस्य प्रातिलोम्यं प्रति इत्यस्य अर्थः भवति। तर्हि प्रातिलोम्यं नाम विरुद्धतया अर्थः आगच्छति। आभिमुख्येन एतत् अनाभिमुख्येन भवति। तर्हि प्रतिगच्छति, अभिगच्छति, प्रतिगच्छति। अभिगच्छति नाम अत्र कश्चित् जनः अस्ति, तं द्रष्टुम् अभिगच्छति। प्रतिगच्छति तं दृष्ट्वा पुनः ततः निर्गच्छति। तस्मात् यथा प्रत्यावर्तनं प्रति इत्यस्य तथा अर्थः अस्ति। प्रति इति
एतस्य प्रातिलोम्यम्, एतस्य नाम प्राक्तनस्य द्रष्टव्यं, प्राक्तनस्य तत्र अभि इत्येतस्य प्रातिलोम्यम् अतिसु इति अभिपूजितार्थे। सत्यम्, एतदस्ति। अतिधनः इत्यादयः शब्दाः सन्ति। अतिधनः नाम अधिक धनवान् इत्यर्थः। अभिपूजितार्थे, अभिपूजितं नाम तत् पूजा विषयकम् अथवा आदरास्पदं किञ्चित्, गौरवास्पदं, गौरवास्पदार्थः अभिपूजितार्थः। तत्र सु अति इत्येतयोः दर्शनं कारयति। अतिसु इति अभिपूजितार्थे। सु इति तु बहुत्र अस्ति। सुकृतम् अथवा सुजनः, सुकविः एवं प्रयुज्यते। किन्तु सु इत्यस्य क्रियापदेन साकं तथा प्रयोगः तथा प्रसिद्धः न दृश्यते। सुगच्छति, सुपठति एवमुच्यते वा? सम्यक् पठति इति अन्यथा एव तन्निरूपणं क्रियते। सुपठति, सुशृणोति अयम् इति तु तथा प्रयोगप्राचुर्यं नास्ति। शास्त्रदृष्ट्या वक्तुं शक्यं, किन्तु शास्त्रस्यापि रूढेः समर्थनमस्ति चेत् सम्यक् पुष्टिर्भवति। रूढेः समर्थनं नास्ति चेत् केवलशास्त्रेण तथा सम्यक् न भवति। तस्मात् योगाद् रूढिर्बलीयसी इत्युच्यते खलु कैश्चित्। योगाद् रूढिर्बलीयसी। योगः शास्त्रं, ततः रूढिर्बलीयसी। शास्त्रे प्रतिपादितोऽप्यर्थः लोके तथा परिचितो नास्ति चेत् प्रयोक्तुं तथा न शक्यते। यथा गत्यर्थकधातूनां कर्तरि क्तप्रत्ययः भवति इति तु अस्ति। एवम् आलोचयामश्चेत् नीञ् प्रापणे इति धातुः, तत्र गतिः दृष्टा भवति, किन्तु तावता एव तस्य कर्तृते क्तप्रत्ययः कुत्रापि नास्ति। कश्चित् प्रयुङ्क्ते चेदपि सः प्रमादो भवति। अहम् एतत् वस्तु नीतः न भवति। तत् शास्त्रसमर्थनमस्ति चेदपि यदि वृद्धप्रयोगस्य समर्थनं तत्र नास्ति, रूढिसमर्थनं नास्ति, तर्हि तत् तथा स्पर्शयोग्यं न भवति। एतत्तु काव्यशास्त्रे तु अप्रसिद्धिदोषः इति अयं कश्चित् दोषः। अप्रसिद्धशब्दप्रयोगः कश्चित् दोषः इत्युच्यते। शास्त्रदृष्ट्या तु साधयितुं शक्यमस्ति, किन्तु लोके न भवति। एवं सु इत्यस्यापि क्रियापदेन तथा प्रयोगः। सु न सूक्तं, तत्र तु नाम सुकथयति, सुवक्ति एवं भवति वा इति अहं पृच्छामि। कृदन्तेन साकं तथा सूक्तं, सुशोभते, स्वागतम् इत्यत्र अस्ति एव, स्वागतं तथा तु अस्ति, किन्तु यथा आगच्छति, प्रतिगच्छति इतिवत् सुगच्छति, अयं सुगच्छति एवम् अर्थः तथा न दृश्यते। अभिपूजितार्थे तयोः प्रयोगः। निर्दुरित्येतयोः प्रातिलोम्यम्। एतयोः प्रातिलोम्यं निर्दुर् इत्यनयोर्भवति। अत्र निस् दुस् इत्यनयोर्ग्रहणं प्रायः नास्ति इति अहं चिन्तयामि। निर्दुर् इति
एतयोः प्रातिलोम्यं भवति। तर्हि सुधनः इत्यादिषु निर्धनः, सत्यं, दुष्करः, सुकरः, सुष्ठु इति तु अव्ययं भवति खलु। सुष्ठु इति तु अव्ययमस्ति। सुयोधनः, दुर्योधनः, अपि च तथा बहुत्र अस्ति। दुर्गमं, दुष्करं, विरुद्धार्थः अस्ति। अपि च सुजनः, दुर्जनः, अपि च अतिमानुषं, निर्मानुषम्। अतिमानुषं नाम तत् मानवातीतं महत् किमपि इति अभिपूजितार्थे एव अस्ति। निर्मानुषम् इत्युक्ते मानुष्यमेव अस्य नास्ति इति वक्तुं निर्मानुषम् इति कथयन्ति। मनुष्यः नास्ति सः। स्तम्भे सभायां न मृगं न मानुषम् इति भागवते वर्णितमस्ति नरसिंहावतारस्य वर्णने। तत्र तु तथा नास्ति। मृगोऽपि नास्ति, मानुषोऽपि नास्ति, न मृगं न मानुषम्। अदृश्यतात्यद्भुतरूपमुद्वहन् स्तम्भे सभायां न मृगं न मानुषम्। बहु स्पष्टमस्ति। निर्दुर् इत्येतयोः प्रातिलोम्यं विरुद्धार्थः भवति। नि अव इति विनिग्रहार्थीयौ। सत्यं, विनिग्रहः अयम् अर्थः। एषः शब्दः अपि अत्र अत्यन्तं पारिभाषिकशब्दः, विनिग्रहः। विनिग्रहः नाम तस्य कंट्रोल इति एकः अर्थः। कंट्रोल अथवा अंडरटेकिंग, संयमनम्। विनिग्रहः, विनिग्रहार्थीयौ नि अव इत्येतौ विनिग्रहार्थीयौ संयमनार्थकौ एव। अत्र हिंदी अर्थः कोऽपि अस्ति वा? नीचे, तदेव अंडरटेकिंग इति मया उक्तं खलु। निग्रहः कदा भवति इति चेत् अस्माद् अधः अस्ति चेत् अंडरटेकिंग भवति। तत् PhD मध्ये अस्माभिः तथा प्रयुज्यते। कस्य अंडर तव PhD अस्ति इति प्रश्नः क्रियते। नीचे इत्येव अर्थः। नीचे नाम तस्य अंडर, तदा तस्य कंट्रोल मध्ये सः अस्ति इत्यपि तत्र अर्थः सिद्धो भवति। यत् नीचे नास्ति तर्हि तत् कंट्रोल मध्येपि न तिष्ठति। एवमेव तत् विनिग्रहार्थः। विनिग्रहार्थीयौ नि अव इति। तर्हि निगृह्णाति अपि च अवगृह्णाति, निगृह्णाति। सत्यं, विनिग्रहार्थः आगच्छति। उत् इति एतयोः प्रातिलोम्यम्। सत्यं, यथा निबध्नाति, उद्बध्नाति। निबध्नाति नाम बन्धनं सम्यक् करोति, उद्बध्नाति नाम बन्धनम् उन्मोचयति। संयमनार्थे आगच्छति निबध्नाति, किन्तु उद्बन्धनं यदस्ति तत् बन्धनस्य मोचनं। तस्मात् उद्बध्नाति। उत्कर्षति, उत्कर्षति नाम उत्कृष्टतां जनयति इत्यर्थः। अथवा
ऊर्ध्वम् आकर्षति एवं उत्कर्षति। गार्ग्यस्य मते गार्ग्यस्य एक एव अर्थः इति आगच्छति। तेषाम् अर्थः अस्ति इति दर्शयति सः तावदेव। किन्तु अन्ये अर्थाः तेषां सन्ति वा न सन्ति वा इत्यत्र सोऽपि किमपि न कथयति। तेषाम् अर्थवत्ता अस्ति वा न वा चेत् नास्ति इति शाकटायनः, अस्ति इति गार्ग्यः। तत् सैम्पल् एवम् अर्थः अस्ति इति प्रदर्शयन् अस्ति। तस्मात् निग्रहः उद्ग्रहः सत्यं। निग्रहः नाम इत्थं भवति, उद्ग्रहः नाम उद्ग्रहणं भवेत्। तत् उपरि अर्थः, तद्विरुद्धार्थः। उद्ग्रहणम् एतत् उद्धारणम् उद्धरणम्। उत्तित्यस्य अर्थः एव साक्षात् ऊर्ध्वम् इत्येव अर्थः। उद्ग्रहणं तद् भवति, निग्रहणम् एव। तस्मात् स्वामिनः किं कुर्वन्ति? स्वामिनः नाम अधिपतयः। स्वामिनः नाम अत्र स्वामिशब्दः किञ्चित् पारिभाषिकः अस्माकं परिसरे। भिन्न स्वामी नाम ईश्वरः, अधिपतिः। स्वामी किं करोति? भृत्यं निगृह्णाति। स्वपुत्रं वा भ्रातरं वा अथवा प्रियं मित्रं वा उद्गृह्णाति, उत्थापयति। भृत्यं निगृह्णाति। विरुद्धार्थः बहु स्पष्टः अस्ति। निमीलति उन्मीलति, विरुद्धार्थः। समिति एकीभावं, सत्यं। समित्युपसर्गः एकीभावं दर्शयति, सत्यम्। एकीभावः तत्र सङ्गमः, सङ्गमनं, सङ्गच्छध्वम्। तत्र कर्मविवक्षा नास्ति चेत् आत्मनेपदी प्रयोगः प्रसिद्धः। गमुलधातोः कर्मविवक्षा नास्ति चेत् आत्मनेपदी प्रयोगः स्यादिति। लोकेपि तथैव सङ्गच्छते इति वक्तव्यं, सङ्गच्छति इति न। सङ्गच्छते इत्यत्र साधु भवति इत्यर्थः। कर्मविवक्षा नास्ति। गृहं गच्छति इत्यत्र कर्म अस्ति, किन्तु सङ्गच्छते इत्यत्र न कर्म। तस्मात् आत्मनेपदीरूपम् इति उच्यते। अतः सङ्गच्छति इति कश्चित् कथयति चेत्, सङ्गच्छति नाम गृहं वा किञ्चित् स्थानं वा प्राप्नोति इत्येव अर्थः। सङ्गच्छते इति प्रयोगे सति साधु भवति इत्यर्थः, सामञ्जस्यं भवति। तस्मात् सम् इति यदस्ति तत् सम्मेलनं, संयोगः, समित्युपसर्गः एकीभावमेव प्रतिपादयति। वि अप इत्येतस्य प्रातिलोम्यं, वि अप इत्येतौ द्वौ अपि एतस्य प्रातिलोम्यं प्रतिपादयतः। सत्यं। संयोगः वियोगः इत्युच्यते। संयोगः वियोगः। अपि च अप सत्यम्। एतत् एवं लोके दृश्यते। सङ्गच्छते अथवा न सङ्गच्छति अपगच्छति। सत्यम्। अपगच्छति नाम अपगच्छ नाम एतत् त्यक्त्वा गच्छतु। अर्थात् तत्र किं भवति? वियोगः विवक्षितो भवति। सङ्गमः इत्यत्र योगः विवक्षितो भवति। अपगच्छति। तस्मात् वि अप इत्येतौ द्वौ अपि एतस्य नाम एकीभावस्य प्रातिलोम्यं वदन्ति। वि अप वियोगः
सर्वत्र तथा न भवति। हिंदी अर्थः अन्यः अस्ति वा? नीचे ऊपर उसका उल्टा अलग, तावानेव अर्थः दत्तः। वि अप इत्येतस्य प्रातिलोम्यम् अनु अनु इति सादृश्यापरभावम्। सादृश्यापरभावं नाम सादृश्यमित्येव अर्थः। सादृश्यस्य पर्यायः तुल्यं, समं, समानम्, एतत् सर्वं सादृश्यापरभावः इत्युच्यते। सादृश्यस्यैव अन्यभावः, अन्यस्वरूपं, सादृश्यापरभावम्। अनु इति सादृश्यापरभावम्। तर्हि अनु इत्यनेन सादृश्यं प्रतिपाद्यते वा? सत्यं, सादृश्यं प्रतिपाद्यते। नामपदेन प्रायः अनुरूपम् इति प्रयोगः क्रियते। क्रियापदेन साकमपि तथा प्रयोगः दृश्यते। यथा अनुवदति, अनुकरोति। कश्चित् करोति, तद्वत् अन्यः करोति चेत् अनुकरोति इत्युच्यते। अनुसरति, कश्चित् सरति, तम अनुसृत्य सरति, अर्थात तद्वत् एव सरति, अनुसरति। तद्वत् इत्यत्रैव सादृशार्थः आगतो भवति। अनु इति सादृश्यापरभावम्। अपि इति संसर्गम्। संसर्गार्थः उच्यते इति वदति। सत्यं, संसर्गार्थः उक्तो भवति अपि इत्यनेन। अन्यस्य संबंधं प्रतिपादयति अपि। रामः अपि गच्छति नाम अन्यः कोऽप्यस्ति इत्यपि अर्थः तत्र अस्ति। संसर्गं द्योतयति। अयम् अपि गच्छति। अपि च अप्ययः, अप्येति इत्यादौ संसर्गार्थः अस्ति। यत् मूलस्थाने लीयते तस्य अप्ययः इति नाम। नदी समुद्रे अप्येति, लयं प्राप्नोति, अप्ययः। अपि च अपिदधाति इत्यादि प्रयोगः अस्ति। पिदधाति, अपिदधाति इत्यत्रापि एवं अपिदधाति आच्छादयति, अपिदधाति संसर्गः। द्वयो अर्थात् अर्थद्वयं योजयति। अपिदधाति, अपिधानम्। पिहितमस्ति इत्यादिकम् उच्यते खलु अस्माभिः। अ इत्यस्य तु लोपः अस्ति। वष्टिभागुरिरल्लोपम् एवमस्ति खलु। वष्टिभागुरिरल्लोपम् अवाप्योरुपसर्गयोः। तस्मात् केवलं पी पी इति श्रूयते, अ तु अस्ति। अपि अपि इति संसर्गं वदति। उप इत्यर्थः कमर्थं दर्शयति इति चेत् उप इत्युपजनम्। उप इत्युपसर्गः। उपजनः नाम सामीप्यम् इत्यर्थः। अत्र कः अर्थः प्रदत्तः अस्ति? समीप। सत्यम्। उप इति समीपार्थः। उपगच्छति, उपस्थितो भवति। सत्यम्। उपसरति, अपसरति। अपसरति भिन्नः अर्थः। उपजनम्, उप इत्युपसर्गस्य अर्थः। तस्मात् उपवृक्षम् इत्यादि शब्दः क्रियते खलु। गुरूपसदनम्, उपसर्पति, समीपं गच्छति इत्यर्थः। अपि च उपनयनम्, संस्कारः अस्ति खलु कश्चित्, उपनयनम्। गुरुकुलं प्रति तं नीत्वा स्थापयन्ति।
तत्प्रक्रियायां यः पूर्वं ब्रह्मचारी नास्ति तस्य नयनं कारयित्वा नाम गुरुः एव तादृशं कर्म कारयित्वा गुरुकुले तं स्थापयति। अर्थात गुरोः सान्निध्यम् इदानीं सः प्राप्तः, अतः सः उपनीतः। उपनयनम् एवं उप इत्यस्य सामीप्यार्थे प्रयोगः दृश्यते। उपकरोति नाम तत् वस्तुतः तथैव अर्थः। सामीप्यार्थ एव तत्र, अर्थात् सामीप्यार्थस्य गन्धः एव तत्र अस्ति। साक्षात् नास्ति चेदपि सामीप्यगन्धः अस्ति। यथा स्वीट् मध्ये घृतस्य गन्धः तिष्ठति, तद्वत् तथा अर्थः तिष्ठति। तो हि कश्चित् कुर्वन् अस्ति, कश्चित् जनः किमपि मुख्यं कार्यं कुर्वन् अस्ति, तस्य कृते साहाय्यं कर्तुम् उद्योगः पार्श्वे किमपि करोति, उपकरोति सः। एवं सर्वत्र स एव अर्थः अस्ति इति वक्तुं न शक्यते। यथा प्राचीनैरुक्तं धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते। तमेव अर्थं साक्षात् प्रतिपादयति। परं पश्यामः।